ॐ पातु नित्यं शिरसि पातु ह्रीं कण्ठदेशके वटुः पातु नाभौ शापदुद्धारणाय च कुरुद्वयं लिङ्गमूले त्वाधारे वटुकः स्वयं सर्वदा पातु ह्रीं बीजं बाह्वोर्युगलमेव च षडङ्गसहितो देवो नित्यं रक्षतु भैरवः ॐ ह्रीं वटुकाय सततं सर्वाङ्गं मम सर्वदा ॐ ह्रीं पादौ महाकालः पातु वीरासनो हृदिः ॐ ह्रूं कालः शिरः पातु कण्ठदेशे तु भैरवः गणराट् पातु जिह्वायामष्टभिः शक्तिभिः सह ॐ ह्रीं दण्डपाणिर्गुह्यामूले भैरवी सहितस्तथा ॐ ह्रीं विश्वनाथः सदा पातु सर्वाङ्गं मम सर्वदः ॐ ह्रूं अन्नपूर्णा सदा पातु चांसौ रक्षतु चण्डिका असिताङ्गः शिरः पातु ललाटं रुरुभैरवः ॐ ह्रीं चण्डभैरवः पातु वक्त्रं कण्ठं श्रीक्रोधभैरवः उन्मत्तभैरवः पातु हृदयं मम सर्वदा ॐ ह्रीं नाभिदेशे कपाली च लिङ्गे भीषणभैरवः संहारभैरवः पातु मूलाधारां च सर्वदा ॐ ह्रूं बाहुयुग्मं सदा भैरवो मम केवलम् हंसबीजं पातु हृदि सोऽहं रक्षतु पादयोः ॐ ह्रीं प्राणापानं समानं च उदानं व्यानमेव च रक्षन्तु द्वारमूले तु दशदिक्षु समन्नतः ॐ ह्रीं प्रणवं पातु सर्वाङ्गे लज्जाबीजौ महाभये ॐ पातु नित्यं शिरसि पातु ह्रीं कण्ठदेशके वटुः पातु नाभौ शापदुद्धारणाय च कुरुद्वयं लिङ्गमूले त्वाधारे वटुकः स्वयं सर्वदा पातु ह्रीं बीजं बाह्वोर्युगलमेव च षडङ्गसहितो देवो नित्यं रक्षतु भैरवः ॐ ह्रीं वटुकाय सततं सर्वाङ्गं मम सर्वदा ॐ ह्रीं पादौ महाकालः पातु वीरासनो हृदिः ॐ ह्रूं कालः शिरः पातु कण्ठदेशे तु भैरवः गणराट् पातु जिह्वायामष्टभिः शक्तिभिः सह ॐ ह्रीं दण्डपाणिर्गुह्यामूले भैरवी सहितस्तथा ॐ ह्रीं विश्वनाथः सदा पातु सर्वाङ्गं मम सर्वदः ॐ ह्रूं अन्नपूर्णा सदा पातु चांसौ रक्षतु चण्डिका असिताङ्गः शिरः पातु ललाटं रुरुभैरवः ॐ ह्रीं चण्डभैरवः पातु वक्त्रं कण्ठं श्रीक्रोधभैरवः
उन्मत्तभैरवः पातु हृदयं मम सर्वदा। ॐ ह्रीं नाभिदेशे कपाली च लिङ्गे भीषणभैरवः। संहारभैरवः पातु मूलाधारां च सर्वदा। ॐ ह्रुं बाहुयुग्मं सदा पद्भैरवो मम केवलम्। हंसबीजं पातु हृदि सोऽहं रक्षतु पादयोः। ॐ ह्रीं प्राणापानं समानं च उदानं व्यानमेव च। रक्षन्तु द्वारमूले तु दशदिक्षु समन्नतः। ॐ ह्रीं प्रणवं पातु सर्वाङ्गे लज्जाबीजौ महाभये। ॐ पातु नित्यं शिरसि पातु ह्रीं कण्ठदेशके। वटुः पातु नाभौ शापदुद्धारणाय च। कुरुद्वयं लिङ्गमूले त्वाधारे वटुकः स्वयं। सर्वदा पातु ह्रीं बीजं बाह्वोर्युगलमेव च। षडङ्गसहितो देवो नित्यं रक्षतु भैरवः। ॐ ह्रीं वटुकाय सततं सर्वाङ्गं मम सर्वदा। ॐ ह्रीं पादौ महाकालः पातु वीरासनो हृदि। ॐ ह्रूं कालः शिरः पातु कण्ठदेशे तु भैरवः। गणराट् पातु जिह्वायामष्टभिः शक्तिभिः सह। ॐ ह्रीं दण्डपाणिर्गुह्यामूले भैरवी सहितस्तथा। ॐ ह्रीं विश्वनाथः सदा पातु सर्वाङ्गं मम सर्वदः। ॐ ह्रूं अन्नपूर्णा सदा पातु चांसौ रक्षतु चण्डिका। असिताङ्गः शिरः पातु ललाटं रुरुभैरवः। ॐ ह्रीं चण्डभैरवः पातु वक्त्रं कण्ठं श्रीक्रोधभैरवः। उन्मत्तभैरवः पातु हृदयं मम सर्वदा। ॐ ह्रीं नाभिदेशे कपाली च लिङ्गे भीषणभैरवः। संहारभैरवः पातु मूलाधारां च सर्वदा। ॐ ह्रुं बाहुयुग्मं सदा पद्भैरवो मम केवलम्। हंसबीजं पातु हृदि सोऽहं रक्षतु पादयोः। ॐ ह्रीं प्राणापानं समानं च उदानं व्यानमेव च। रक्षन्तु द्वारमूले तु दशदिक्षु समन्नतः। ॐ ह्रीं प्रणवं पातु सर्वाङ्गे लज्जाबीजौ महाभये। ॐ पातु नित्यं शिरसि पातु ह्रीं कण्ठदेशके। वटुः पातु नाभौ शापदुद्धारणाय च। कुरुद्वयं लिङ्गमूले त्वाधारे वटुकः स्वयं। सर्वदा पातु ह्रीं बीजं बाह्वोर्युगलमेव च। षडङ्गसहितो देवो नित्यं रक्षतु भैरवः।
ॐ ह्रीं वटुकाय सततं सर्वाङ्गं मम सर्वदा। ॐ ह्रीं पादौ महाकालः पातु वीरासनो हृदिः। ॐ ह्रूं कालः शिरः पातु कण्ठदेशे तु भैरवः। गणराट् पातु जिह्वायामष्टभिः शक्तिभिः सह। ॐ ह्रीं दण्डपाणिर्गुह्यामूले भैरवी सहितस्तथा। ॐ ह्रीं विश्वनाथः सदा पातु सर्वाङ्गं मम सर्वदः। ॐ ह्रूं अन्नपूर्णा सदा पातु चांसौ रक्षतु चण्डिका। असिताङ्गः शिरः पातु ललाटं रुरुभैरवः। ॐ ह्रीं चण्डभैरवः पातु वक्त्रं कण्ठं श्रीक्रोधभैरवः। उन्मत्तभैरवः पातु हृदयं मम सर्वदा। ॐ ह्रीं नाभिदेशे कपाली च लिङ्गे भीषणभैरवः। संहारभैरवः पातु मूलाधारां च सर्वदा। ॐ ह्रूं बाहुयुग्मं सदा भैरवो मम केवलम्। हंसबीजं पातु हृदि सोऽहं रक्षतु पादयोः। ॐ ह्रीं प्राणापानं समानं च उदानं व्यानमेव च। रक्षन्तु द्वारमूले तु दशदिक्षु समन्नतः। ॐ ह्रीं प्रणवं पातु सर्वाङ्गे लज्जाबीजौ महाभये। ॐ पातु नित्यं शिरसि पातु ह्रीं कण्ठदेशके। वटुः पातु नाभौ शापदुद्धारणाय च। कुरुद्वयं लिङ्गमूले त्वाधारे वटुकः स्वयं। सर्वदा पातु ह्रीं बीजं बाह्वोर्युगलमेव च। षडङ्गसहितो देवो नित्यं रक्षतु भैरवः। ॐ ह्रीं वटुकाय सततं सर्वाङ्गं मम सर्वदा। ॐ ह्रीं पादौ महाकालः पातु वीरासनो हृदिः। ॐ ह्रूं कालः शिरः पातु कण्ठदेशे तु भैरवः। गणराट् पातु जिह्वायामष्टभिः शक्तिभिः सह। ॐ ह्रीं दण्डपाणिर्गुह्यामूले भैरवी सहितस्तथा। ॐ ह्रीं विश्वनाथः सदा पातु सर्वाङ्गं मम सर्वदः। ॐ ह्रूं अन्नपूर्णा सदा पातु चांसौ रक्षतु चण्डिका। असिताङ्गः शिरः पातु ललाटं रुरुभैरवः। ॐ ह्रीं चण्डभैरवः पातु वक्त्रं कण्ठं श्रीक्रोधभैरवः। उन्मत्तभैरवः पातु हृदयं मम सर्वदा। ॐ ह्रीं नाभिदेशे कपाली च लिङ्गे भीषणभैरवः। संहारभैरवः पातु मूलाधारां च सर्वदा। ॐ ह्रूं बाहुयुग्मं सदा भैरवो मम केवलम्। हंसबीजं पातु
हृदि सोऽहं रक्षतु पादयोः ॐ ह्रीं प्राणापानं समानं च उदानं व्यानमेव च रक्षन्तु द्वारमूले तु दशदिक्षु समन्नतः ॐ ह्रीं प्रणवं पातु सर्वाङ्गे लज्जाबीजौ महाभये ॐ पातु नित्यं शिरसि पातु ह्रीं कण्ठदेशके वटुः पातु नाभौ शापदुद्धारणाय च कुरुद्वयं लिङ्गमूले त्वाधारे वटुकः स्वयं सर्वदा पातु ह्रीं बीजं बाह्वोर्युगलमेव च षडङ्गसहितो देवो नित्यं रक्षतु भैरवः ॐ ह्रीं वटुकाय सततं सर्वाङ्गं मम सर्वदा ॐ ह्रीं पादौ महाकालः पातु वीरासनो हृदिः ॐ ह्रूं कालः शिरः पातु कण्ठदेशे तु भैरवः गणराट् पातु जिह्वायामष्टभिः शक्तिभिः सह ॐ ह्रीं दण्डपाणिर्गुह्यामूले भैरवी सहितस्तथा ॐ ह्रीं विश्वनाथः सदा पातु सर्वाङ्गं मम सर्वदः ॐ ह्रूं अन्नपूर्णा सदा पातु चांसौ रक्षतु चण्डिका असिताङ्गः शिरः पातु ललाटं रुरुभैरवः ॐ ह्रीं चण्डभैरवः पातु वक्त्रं कण्ठं श्रीक्रोधभैरवः उन्मत्तभैरवः पातु हृदयं मम सर्वदा ॐ ह्रीं नाभिदेशे कपाली च लिङ्गे भीषणभैरवः संहारभैरवः पातु मूलाधारां च सर्वदा ॐ ह्रूं बाहुयुग्मं सदा भैरवो मम केवलम् हंसबीजं पातु हृदि सोऽहं रक्षतु पादयोः ॐ ह्रीं प्राणापानं समानं च उदानं व्यानमेव च रक्षन्तु द्वारमूले तु दशदिक्षु समन्नतः ॐ ह्रीं प्रणवं पातु सर्वाङ्गे लज्जाबीजौ महाभये इति श्रीकालभैरवब्रह्मकवचं सम्पूर्णम्।